ओम श्री गुरुभ्यो नमः हरिः ओम आगमार्थं तु देवानांगमनार्थं तु रक्षतां कुरु हिंतारवन् नित्यं देवताह्वरलाञ्छनं एष रक्षो हर श्रीमान्तर्भासविराजनः अनेन घण्टामभ्यर्थवारजेत्तामनोहरं देहो देवालयः प्रोक्तो जीवो देवसदाशिवः त्यजेरज्ञाननिर्माल्यं सोऽहं भावेन पूजयेत् उत्तप्तोऽतुलकाञ्चनैररचितं तुङ्गाङ्गरङ्गस्थलं शुद्धस्फाटिकवृत्तिका विलसति स्तम्भैश्चहिमेषुभैः द्वारीश्चामरर्तनाजघटिते शोभाविहिमण्डितैः छत्रान्नीरभजत्रङ्गडबलैः प्रोद्भासते स्वस्तिकैः मुक्ताजालविलम्ब्रमण्टपयुते श्रेष्ठसोपानकैः नानारत्नविरम्बितैश्चकलैर्तन्द्रोपावकं माणिक्योज्ज्वलदीपदैः लक्ष्मीविलासात्मनं ध्यायेन्मण्डपमर्तनेरुकुलशैः एवं सार्गः मण्डपं ध्यात्वा द्वारपालकपूजां करिष्ये। ओं पूर्वद्वारे द्वारश्रीर्महाधात्रैर्मविधात्रैर्मः दक्षिणद्वारे द्वारश्रीर्मः चन्दान्मः प्रथन्दान्मः पश्चिमद्वारे द्वारश्रीर्मः जजाय नमः विजयाय नमः उत्तरद्वारे द्वारश्रीर्मः शङ्खनिधये नमः पुष्पनिधये नमः द्वारपालकपूजां समर्पयामि। ओं ह्रीं परमात्मादिशेषगुरुपारम्पर्यक्रमेण स्वरूपादां पुनः यावत्तावत् प्रणौमि आसनमन्त्रस्य पृथिव्याः मेरुपृष्ठऋषिः सुतलं छन्दः कूर्मो देवता आधारशक्तिकमलासनाय नमः प्रत्युत्तया धृता लोका देवीत्वमष्टुना धृता पञ्चधारजमान् देवी पवित्रं गुरुनासनं कूर्मासनाय नमः अपसर्पन्तु ते भूता ये भूता भूमि संस्थिताः ये भूता विघ्नकर्तारस्तेन सन्तुषवादिनः तीक्ष्णदमष्ट्रमः काया कल्पान्तदहनोपमा भैरवाय नमस्तुभ्यमनुज्ञान् धातुमर्हसि अपक्रामन्तु भूताद्या सर्वेते भूमिमार्गाः सर्वेषां विरोधेन ब्रह्मकर्मसमारभे। ओं क्षं ब्रं लं यं अस्त्राय फट् ओं गुरुभ्यो नमः गङ्गणप्रदे नमः दुर्गाजीमाक्षं क्षेत्रपालान्वसं सरस्वती नमः परमात्मने नमः प्रणवस्य परब्रह्म ऋषिः देवी गायत्री छन्दः परब्रह्म परमात्मा देवता प्राणायामे विनियोगः। ओं भूः ओं भुवः ओं स्वः ओं महः ओं जलः तपः ओं सत्यम्। ओम आपो ज्योतिरसोपदं ब्रह्मभूर्भुवस्वरोम ओं नमो नारायणाय। गंगाद्या सर्वतीर्था सन्निहिताः सन्तु श्रीगंगे श्रीभागीरथे तच्छंयोरावृणैवह गातुं यज्ञाय गातुं यज्ञपतजनैमे स्वस्तिरस्नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वन्निगातु भैषजम् शन्नो अस्तु द्विपदे शञ्चतुष्पदे ओं शान्ति शान्ति शान्तिः आत्मशरीरशुद्धिरस्तु। कलशार्चनं करिष्ये कलहस्य मुखे विष्णुकण्ठे रुद्रमारिताः मूले तत्र स्थितो ब्रह्मा मध्ये मातृगणाः स्मृताः कुक्षुसागराः सर्वे सप्तद्वीपाः सुन्दराः ऋग्वेदोऽथ यजुर्वेदसामवेदो ह्यधर्वणः अङ्गैश्च सर्वे कलहं समाहिताः अत्र गायत्री सावित्री शान्तिपुष्टिकरी तथा आयान्तोपमदेहस्य दुर्दक्षकारकाः सर्वे समुद्राश्रितस्तीर्थानि जलानदाः गङ्गे च यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु। कलशदेवताभ्यो नमः ध्यान आवाहनानि षोडशोपचारपूजाः समर्पयामि। आत्मने नमः अन्तरात्मे परमात्मने नमः गन्धपुष्पाक्षतधूपदीपनैवेद्य नमस्कारादि सर्वोपचारपूजाः समर्पयामि। स्वदक्षिणदिग्भागे भूमौ चतुरस्रमण्डलं कृत्वा व्यापकमण्डलाय नमः इति सम्पूज्य रक्षार्थमाधारं शङ्खन्निधाय ॐ ॐ ॐ इति प्रणवेन जलमापूर्य शङ्खाय नमः चक्राय नमः क्षं नरहि भवाटम् अमृते भव शङ्खं चन्द्रार्कदैवत्यं मध्ये वरुणदेवता पृष्ठे प्रजापत्यत्र अग्रे गङ्गा सरस्वती पाञ्चजन्याय पद्मगर्भाय देविः तन्न शङ्खप्रचोदयात् पाञ्चजन्याय पद्मगर्भाय देविः तन्न शङ्खप्रचोदयात् पाञ्चजन्याय पद्मगर्भाय देविः तन्न शङ्खप्रचोदयात्। शङ्खतीर्थं कलशोदके निक्षिप्य देवस्य मूर्ध्निस्त्रिः प्रोक्ष्य पूजोपकरणं प्रोक्ष्य आत्मानं प्रोक्ष्य शङ्खमध्यसि तन्तोजं भ्रावितं केशवोपरि अङ्गलग्नमनुष्याणां ब्रह्महत्यायुधं दहेत्। ओं भोदीपदेविरूपस्त्वं कर्मसाक्षिः विघ्नकृत यावत् कर्मसमाप्तिः स्यात् तावत् त्वं सुस्थिरो भव। दीपाधारचन्द्रा नमः महालक्ष्मी नमः षोडशोपचारपूजाः समर्पयामि। ओं करिष्यमाणकर्मणः निर्विघ्नेन परिमाप्त्यर्थं श्रीमहागणपतिप्रसादत्यर्थं महागणपतिपूजां करिष्ये। हस्ते ओं गणानान्त्वा गणपतिं भवामहे कविं कवीनां उपमश्रवस्त्रं ज्येष्ठदानं ब्रह्मणां ब्रह्मणस्पदान शृण्वन्नोतिभिः श्रीसादनम्। ओं भूर्भुवस्वरों श्रीमन्महागणाधीश्वरम् आवाहयामि। आवाहितमहागणाधीश्वराय नमः। ओं सुमुखाय नमः एकदन्ताय नमः कपिलाय नमः गजकर्णकाय नमः लम्बोदराय नमः विकटाय नमः विघ्नराजाय नमः गणाधिपाय नमः धूम्रकेतवे नमः गणाध्यक्षाय नमः फालचन्द्राय नमः गजाननाय नमः महागणपतये नमः। द्वादशनामपूजां समर्पयामि। ध्यानं समर्पयामि आवाहनं समर्पयामि पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनं समर्पयामि स्नानं समर्पयामि वस्त्रं समर्पयामि उपवीतं समर्पयामि आभरणं समर्पयामि गन्धपुष्पाक्षतान् समर्पयामि धूपमाघ्रापयामि। वनस्पतिरसो गन्धाढ्यो धूपोत्तमाग्रे सर्वदेवानां धूपोऽयं प्रतिगृह्यतां धूपमाघ्रापयामि।
साध्यन्द्रपत्युक्तमन्दिना ज्योतिर्मया मया दीपं ग्रहाण देवेशापः दीपं दर्शयामि नैवेद्यार्थे विश्वामित्र ऋषिः गायत्री छन्दसविदारेवता तत्सवितुर्वरेण्यं भर्गो देवश्रीमिः धियो यो नः प्रचोदयात् क्षममृदी भव सत्यं त्वर्तेन परिषञ्चामि महागणपतये नमः नैवेद्यार्थे इदं कदलीफलं च महानैवेद्यं निवेदयामि तत्सदमृतमस्तु अमृतो भस्मोदि स्वाहा ओम प्राणाय स्वाहा अपानाय स्वाहा व्यानाय स्वाहा उदानाय स्वाहा स्वानाय स्वाहा ओम ब्रह्मणे स्वाहा कृपया प्ररक्षिता मध्ये मध्ये अमृतवान् इयं समर्पयामि महागणपतये नमः समर्पिता कदलीफलं च महानैवेद्यं विसर्जयामि तृप्तिरस्तु नीराजने नियोगः नीराजनार्थे पुष्पाक्षतां समर्पयामि सकलाराधने स्वर्चितमस्तु क्षेत्रस्याधिपतिं प्रार्थयेत् ओम क्षेत्रस्य पतिनामजगं हितेने पतिनामसि कामश्वं पोषजित्वादनो प्रणादिकृषे क्षेत्रपालाय नमः वास्तोऽष्पदे प्रतिजानीह्यस्मान् स्वावेशो रमीवो भवानः यत्ते महे प्रतिदन्नो जलस्पशन्न एतत्पदे मीवः वास्तोऽष्पदे विश्वारूपाण्याभिषन् सका आसुरेव एदनः गणपतिक्षेत्रपाल वास्तोऽष्पदिभ्यां नमः प्रार्थयामि नमस्करोमि ओम सुमुखश्रीकरन्तश्चाकपिलो गजगन्नकः लम्बोदरश्च विकटो विघ्ननादो गणाधिपः धूम्रकेतुर्गणाध्यक्षः पालचन्द्रो गजाननः द्वादशैतानिनामानीः पडेषु प्रियानपि विद्यारम्भे विवाहे प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते शुक्राम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनो ध्यायेत् सर्वविघ्नोपशान्तरे ओम स्वस्ति श्रीकृष्णकृष्णाद्य भगवतो महापुरुषस्य वासुदेवस्य विष्णोराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्धे श्वेतवराह कल्पे वैवस्वतमनन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखण्डे महामेरोर्दक्षिणे पार्श्वे गोदावर्याः गोकर्णमण्डले शालिवाहनशकवर्षे उद्दावतारे अस्मिन् वर्तमानेन व्यावहारिके प्रभवारिषष्टिसंवत्सराणां मध्ये क्रोधिनामसंवत्सरस्य दक्षिणाजने वर्षऋतौ श्रावणमासे शुक्लपक्षेऽद्य द्वितीयायां तिथौ वासरस्तो भौमवासरयुक्तायां शुभवार शुभयोग शुभकर्ण शुभतिथि शुभनक्षत्रयुक्तायाम् एवं गुणविशेषणविशिष्टायां शुभतिथौ विद्यमान्याः गीता बसंतीनां याः धनिष्ठा नक्षत्रे कुंभराशौ जातायाः महेश फलानीनां याः आश्लेषा नक्षत्रे कर्काटकराशौ जातस्य अन्यसेवाकृतॄणां श्वेतानां याः अश्विनी नक्षत्रे मेषराशौ जातायाः मुनिराजनाभधेयस्य आश्लेषा नक्षत्रे कर्काटकराशौ जातस्य सुनीतानां याः पूर्वाभाद्रा नक्षत्रे कुंभराशौ जातायाः राघवेन्द्र शेट्टिनामधेयस्य मूला नक्षत्रे धनुराशौ जातायाः मंजुनाथ स्वामिनां याः मघा नक्षत्रे सिंहराशौ जातस्य निर्मला नागराजनामधेयस्य अनुराधा नक्षत्रे वृश्चिकराशौ जातस्य हरीश नामधेयस्य कृत्तिका नक्षत्रे वृषभराशौ जातस्य गजेन्द्राचार्यनामधेयस्य चित्रा नक्षत्रे चित्तानक्षत्रे कन्या राशौ जातस्य नागरत्नम्मानां याः नागरत्नानां याः उत्तराभाद्रा नक्षत्रे मीनराशौ जातायाः अशोकनामधेयस्य ज्येष्ठा नक्षत्रे वृश्चिकराशौ जातस्य श्रीनिकानां याः श्रवणा नक्षत्रे मकरराशौ जातायाः अश्विनी कुमारी रविकुमारनामधेयस्य पुष्या नक्षत्रे कर्काटकराशौ जातायाः मंजुनाथयन्नामधेयस्य मघा नक्षत्रे सिंहराशौ जातस्य जगदीशनामधेयस्य उत्तराषाढ़ा नक्षत्रे मकरराशौ जातायाः पुरुषोत्तमनामधेयस्य हस्ता नक्षत्रे कन्या राशौ जातस्य सुमंगलानां याः चित्ता नक्षत्रे कन्या राशौ जातायाः शशिकलानां याः श्रवणा नक्षत्रे मकरराशौ जातायाः शिवराजनामधेयस्य अश्विनी नक्षत्रे मकरराशौ जातस्य अश्विनी नक्षत्रे मेषराशौ जातस्य जगदीशनामधेयस्य उत्तराषाढ़ा नक्षत्रे मकरराशौ जातस्य अरुणानां याः आर्द्रा नक्षत्रे मिथुनराशौ जातायाः महान्तेश नागरलेनामधेयस्य स्वाति नक्षत्रे तुलाराशौ जातस्य मधुसूदननामधेयस्य श्रवणा नक्षत्रे मकरराशौ जातस्य आश्लेष आशा शेट्टीनां याः रेवती नक्षत्रे मीनराशौ जातायाः नागार्जुननामधेयस्य आर्द्रा नक्षत्रे मिथुनराशौ जातस्य हेमावतीनां याः पुष्या नक्षत्रे कर्काटकराशौ जातायाः जनार्दन सिंहनामधेयस्य उत्तराषाढ़ा नक्षत्रे धनुराशौ जातायाः उत्तराषाढ़ा नक्षत्रे मकरराशौ जातायाः
बसवराजनामधेयस्य मूलानकृत्रे धनुराशोजाताजाः महादेवस्वामीनां नामधेयस्य रोहिणीनक्षत्रे वृषभराशोजातस्य मञ्जुनाथनामधेयस्य मघानक्षत्रे सिंहराशोजातस्य पञ्चाक्षरय्यनामधेयस्य उत्तराफल्गुनीनक्षत्रे कन्याराशोजातायाः कोमलानाम्याः मघानक्षत्रे सिंहराशोजातस्य उमेशयन्नामधेयस्य कृत्तिकानक्षत्रे वृषभराशोजातायाः जातस्य शशिकुमारनामधेयस्य धनिष्ठानक्षत्रे मकरराशोजातस्य पुनीत मोहन्नामधेयस्य मघानक्षत्रे सिंहराशोजातस्य चन्नप्प अंजनगौडनामधेयस्य अनुराधानक्षत्रे श्रीगणाशोजातस्य श्रीशैलय्यनामधेयस्य आश्लेषानक्षत्रे कर्काटकराशोजातायाः जगदीशनामधेयस्य जगदीश गिरिया नायकनामधेयस्य पुष्यानक्षत्रे कर्काटकराशोजातस्य मौलसापनामधेयस्य पुष्यानक्षत्रे कर्काटकराशोजातस्य सुमित्रानाम्याः चतुर्जानक्षत्रे कुम्भराशोजातस्य राजूज्योतीनाम्याः भरणीनक्षत्रे मेषराशोजातायाः अक्षतानाम्याः चतुर्जानक्षत्रे कुम्भराशोजातायाः गुरुस्वामीनामधेयस्य पुनर्सोनक्षत्रे कर्काटकराशोजातस्य गिरिधरनामधेयस्य भरणीनक्षत्रे मेषराशोजातस्य भव्या चेतन्नामधेयस्य मघानक्षत्रे सिंहराशोजातस्य अरविन्दरेड्डीनामधेयस्य भरणीनक्षत्रे मेषराशोजातस्य लक्ष्मीनामधेयनाम्याः भरणीनक्षत्रे मेषराशोजातायाः सन्तोषनामधेयस्य चतुर्जानक्षत्रे कुम्भराशोजातस्य रामलिङ्गे गौडनामधेयस्य चित्तानक्षत्रे तुलाराशोजातायाः गोलप्पनामधेयस्य चित्तानक्षत्रे कन्याराशोजातायाः सुरेशनामधेयस्य पुष्यानक्षत्रे कर्काटकराशोजातस्य मञ्जुनाथनामधेयस्य मघानक्षत्रे सिंहराशोजातस्य कुम्भण्णानाम्याः नामधेयस्य मृगशिरानक्षत्रे मिथुनराशोजातायाः शरणप्पनामधेयस्य आर्द्रानक्षत्रे मकरराशोजातस्य ईरप्पवीराधारनामधेयस्य रोहिणीनक्षत्रे वृषभराशोजातस्य प्रदीपनामधेयस्य उत्तराषाढानक्षत्रे मकरराशोजातस्य धनकेसरीनाम्याः रोहिणीनक्षत्रे कर्काटकराशोजातस्य सुरेशनामधेयस्य अनुराधानक्षत्रे श्रीगणाशोजातस्य शशिकुमारनामधेयस्य श्रवणानक्षत्रे मकरराशोजातस्य मधुकेश्वरीनाम्याः महेशमूर्तीनामधेयस्य मघानक्षत्रे सिंहराशोजातस्य वीणा बीके नाम्याः आश्लेषानक्षत्रे कर्काटकराशोजातस्य आकाश जगदीशनामधेयस्य उत्तराभाद्रानक्षत्रे मीनराशोजातायाः रोहित शशिकान्त नारायणनामधेयस्य आश्लेषानक्षत्रे कर्काटकराशोजातस्य चन्नकेशवनामधेयस्य रेवतीनक्षत्रे मीनराशोजातस्य मधुनाम्याः मघानक्षत्रे सिंहराशोजातस्य मञ्जुलानाम्याः मघानक्षत्रे सिंहराशोजातायाः पल्लवीनाम्याः उत्तराफल्गुनीनक्षत्रे कन्याराशोजातायाः यल्लम्मानाम्याः ज्येष्ठानक्षत्रे वृश्चिकराशोजातायाः निषेमप्पनामधेयस्य पूर्वाभाद्रानक्षत्रे कुम्भराशोजातायाः गंगाधर रजन्नामधेयस्य हस्तानक्षत्रे कन्याराशोजातस्य शशिशङ्करनामधेयस्य उत्तराषाढानक्षत्रे मकरराशोजातस्य अर्चनानाम्याः मघानक्षत्रे सिंहराशोजातायाः लिङ्गराजनामधेयस्य भरणीनक्षत्रे मेषराशोजातस्य मञ्जुनाथ भानुप्रकाशनामधेयस्य मृगशिरानक्षत्रे वृषभराशोजातस्य हिरण्यनामधेयस्य हिरण्यवीरप्प नामधेयस्य भरणीनक्षत्रे मेषराशोजातस्य राघवेन्द्रनामधेयस्य रेवतीनक्षत्रे मीनराशोजातस्य योगेश नामधेयस्य मूलानक्षत्रे धनुराशोजातस्य महेश नामधेयस्य मघानक्षत्रे सिंहराशोजातस्य तिलवराज नामधेयस्य भरणीनक्षत्रे मेषराशोजातस्य
उमेशनाभ्रयस्य कृतिकानक्षत्रे वृषभनाशोजातस्य यशिकानाम्न्याः मूलानक्षत्रे धनुराशोजातस्य नागेशनाभ्रयस्य अनुराधानक्षत्रे वृश्चिकराशोजातस्य चन्दनानाम्न्याः पूर्वाषाढानक्षत्रे धनुराशोजातस्य शिवकुमारनाभ्रयस्य श्रवणानक्षत्रे मकरनाशोजातस्य रोजानाम्न्याः स्वातिनक्षत्रे तुलाराशोजातस्य जाताजाः रञ्जितानाम्न्याः चित्तानक्षत्रे तुलाराशोजाताजाः विरूपाक्षस्वामिनाभ्रयस्य रोहिणीनक्षत्रे वृषभनाशोजातस्य विजयनाभ्रयस्य रोहिणीनक्षत्रे वृषभनाशोजातस्य प्रवीणनाभ्रयस्य रोहिणीनक्षत्रे वृषभनाशोजातस्य मञ्जुनाथनाभ्रयस्य आर्द्रानक्षत्रे मिथुननाशोजातस्य नन्दानाम्न्याः अनुराधानक्षत्रे वृश्चिकराशोजातस्य शरत्कुमारनाभ्रयस्य शरत्कुमार वसन्तनायकनाभ्रयस्य पुष्यानक्षत्रे कर्काटकनाशोजातस्य सनत्कुमारनाभ्रयस्य श्रवणानक्षत्रे मकरनाशोजातस्य प्रभानाम्न्याः प्रार्थनाभ्रयस्य पूर्वाभाद्रानक्षत्रे कुम्भनाशोजाताजाः राजेन्द्रनाभ्रयस्य मृगशिरानक्षत्रे मिथुननाशोजातस्य शान्तकुमारनाभ्रयस्य पूर्वाषाढानक्षत्रे मकरनाशोजातस्य चन्द्रशेखरनाभ्रयस्य रेवतीनक्षत्रे मीननाशोजातस्य धर्मिक कार्तिकनाभ्रयस्य पुष्यानक्षत्रे कर्काटकनाशोजातस्य महेशनाभ्रयस्य मघानक्षत्रे सिंहनाशोजातस्य सत्यनारायणगुप्तनाभ्रयस्य ज्येष्ठानक्षत्रे वृश्चिकनाशोजातस्य चेतन्नाभ्रयस्य रेवतीनक्षत्रे मीननाशोजातस्य श्यामसुन्दरनाभ्रयस्य हस्तानक्षत्रे कन्यानाशोजातस्य भरत्कुमारनाभ्रयस्य मूलानक्षत्रे धनुराशोजातस्य लक्ष्मी नाम्न्याः भरणीनक्षत्रे यशनाशोजाताजाः अजय करण्ढेनाम्न्याः नामधेयस्य श्रवणानक्षत्रे मकरनाशोजातस्य डिम्पित् आचारनाभ्रयस्य आश्लेषानक्षत्रे कर्काटकनाशोजातस्य मृत्युञ्जय केरूरनाभ्रयस्य मूलानक्षत्रे धनुराशोजातस्य हनुमन्तराजनाभ्रयस्य चित्तानक्षत्रे तुलाराशोजातस्य नागरत्नानाम्न्याः अनुराधानक्षत्रे वृश्चिकनाशोजातस्य श्रुति अनन्तनाभ्रयस्य उत्तराफल्गुनीनक्षत्रे कन्याराशोजातायाः नेत्रावती नाभ्रयस्य महादेश्वरनाभ्रयस्य रोहिणीनक्षत्रे वृषभनाशोजातस्य बसन्तकुमारनाभ्रयस्य पूर्वाषाढानक्षत्रे धनुराशोजातस्य टीयं सतीश महाक्षप्प कल्याणीनाम्न्याः हस्तानक्षत्रे कन्याराशोजातस्य ज्योतिशेट्टीनाम्न्याः धनिष्ठानक्षत्रे मकरनाशोजातस्य वृषभराजनाभ्रयस्य अश्विनीनक्षत्रे व्यसनाशोजातस्य कृष्णमूर्तिनाभ्रयस्य पूर्वाषाढानक्षत्रे धनुराशोजातस्य मञ्जुनाथनन्दीहल्लीनाभ्रयस्य उत्तरा फल्गुनीनक्षत्रे जातस्य धेनित्नाभ्रयस्य पुष्यानक्षत्रे कर्काटकनाशोजातस्य महान्तेश शिवानन्दनाभ्रयस्य मृगशिरानक्षत्रे मिथुनराशोजातस्य सुरेशनाभ्रयस्य मृगशिरानक्षत्रे मिथुनराशोजातस्य रवि आचार्यनाभ्रयस्य चित्तानक्षत्रे तुलाराशोजातस्य चन्द्रशेखरनाभ्रयस्य रेवतीनक्षत्रे मीननाशोजातस्य प्रतीकनाभ्रयस्य रोहिणीनक्षत्रे वृषभनाशोजातस्य रवि बसवराजपाटीलनाभ्रयस्य उत्तराफल्गुनीनक्षत्रे कन्यानाशोजातस्य सुकेशनाभ्रयस्य श्रवणानक्षत्रे मकरनाशोजातस्य शारदानाम्न्याः पूर्वाषाढानक्षत्रे मकरनाशोजातस्य दीपिकानाम्न्याः पूर्वाभाद्रानक्षत्रे कुम्भनाशोजातस्य उमेशनाभ्रयस्य कृत्तिकानक्षत्रे वृषभनाशोजातस्य सुमा रामप्पनाभ्रयस्य पूर्वाभाद्रानक्षत्रे कुम्भनाशोजातस्य शङ्करशेट्टनाभ्रयस्य शङ्करशेट्टिगारनाभ्रयस्य हस्तानक्षत्रे कन्याराशोजातस्य राजेश्वरीनाम्न्याः विशाखानक्षत्रे तुलाराशोजातायाः रुद्रस्वामीनाम्न्याः नाभ्रयस्य पुष्यानक्षत्रे कर्काटकनाशोजातस्य मञ्जुनाथनाभ्रयस्य अश्विनीनक्षत्रे मेधराशोजातस्य कार्तिक स्वामिनाभ्रयस्य अश्लेषानक्षत्रे कर्काटकनाशोजातस्य सन्तोषनाभ्रयस्य चित्तानक्षत्रे तुलाराशोजातस्य रामकृष्णनाभ्रयस्य शतविशानक्षत्रे कुम्भनाशोजातस्य अम्बिकानाम्न्याः हस्तानक्षत्रे कन्याराशोजातायाः सदानन्दनाभ्रयस्य श्रवणानक्षत्रे मकरनाशोजातायाः किरण्नाभ्रयस्य मृगशिरानक्षत्रे वृषभनाशोजातस्य तेजस्विनीनाम्न्याः
उत्तराभाद्रानक्षत्रे मीनराशौ जाता जाः श्रीदेवीनां याः हस्तानक्षत्रे कन्याराशौ जाता जाः उमेशनाभ्रयस्य उत्तराषाढानक्षत्रे मकरराशौ जाता जाः मरुळ सिद्धप्पनाभ्रयस्य पूर्वाफल्गुनी नक्षत्रे कन्याराशौ जाता जाः मनोजनाभ्रयस्य मुखानक्षत्रे सिंहराशौ जातस्य गणेश कामत्नाभ्रयस्य आश्लेषानक्षत्रे कर्काटकराशौ जातस्य गंगाधरनाभ्रयस्य उत्तराषाढानक्षत्रे मकरराशौ जाता जाः शिवानन्दनाभ्रयस्य श्रवणानक्षत्रे मकरराशौ जातस्य राघवेन्द्रनाभ्रयस्य रेवतीनक्षत्रे मीनराशौ जातस्य कार्तिकगौटरनाभ्रयस्य हस्तानक्षत्रे कन्याराशौ जातस्य महालिङ्गगौडन मञ्जेगौडनाभ्रयस्य अश्विनीनक्षत्रे मेषराशौ जातस्य बालसुब्रह्मण्यनाभ्रयस्य पूर्वाषाढानक्षत्रे मकरराशौ जातस्य कब्बले गौडनाभ्रयस्य मृगशिरानक्षत्रे वृषभराशौ जातस्य श्रीशैलनाभ्रयस्य पुष्यानक्षत्रे कर्काटकराशौ जातस्य राघवेन्द्र आरडीनाभ्रयस्य अश्विनीनक्षत्रे मेषराशौ जातस्य शशिकुमारनाभ्रयस्य मृगशिरानक्षत्रे वृषभराशौ जातस्य श्रीनिवास कामत्नाभ्रयस्य शतभिषानक्षत्रे कुम्भराशौ जातस्य राघवेन्द्रनामधेयस्य रोहिणीनक्षत्रे वृषभराशौ जातस्य चन्नप्प बसवन्नवर्णाभ्रयस्य उत्तराभाद्रानक्षत्रे मीनराशौ जातस्य अनिलकुमारनाभ्रयस्य कृत्तिकानक्षत्रे वृषभराशौ जातस्य वर्षानाम्याः रोहिणीनक्षत्रे वृषभराशौ जातस्य सङ्गीतानाम्याः श्रवणानक्षत्रे मकरराशौ जातस्य सतीशनाभ्रयस्य हस्तानक्षत्रे कन्याराशौ जातस्य दिव्यश्रीनाम्याः आर्द्रानक्षत्रे मिथुनराशौ जाता जाः गीतानाम्याः धनिष्ठानक्षत्रे मकरराशौ जाता जाः सन्तोषनाभ्रयस्य अश्विनीनक्षत्रे मेषराशौ जातस्य लोहितकुमारनाभ्रयस्य भरणीनक्षत्रे मेषराशौ जातस्य रुद्रेशनाभ्रयस्य शतभिषानक्षत्रे कुम्भराशौ जातस्य उमाशङ्करय्यनाभ्रयस्य मृगशिरानक्षत्रे वृषभराशौ जातस्य मङ्गलानाम्याः मघानक्षत्रे सिंहराशौ जाता जाः उदयनाभ्रयस्य उत्तरानक्षत्रे कन्याराशौ जाता जाः देवराज शिवप्पनाभ्रयस्य विशाखानक्षत्रे तुलाराशौ जाता जातस्य बसवराजगट्टिनाभ्रयस्य मूलानक्षत्रे धनुराशौ जातस्य वेङ्कटेशनाभ्रयस्य हस्तानक्षत्रे कन्याराशौ जातस्य सेवन्तराज HP नाभ्रयस्य पूर्वाभाद्रानक्षत्रे कुम्भराशौ जातस्य राजेश्वरीनाम्याः चित्तानक्षत्रे तुलाराशौ जातस्य कुण्डलिकनाभ्रयस्य पुष्यानक्षत्रे कर्काटकराशौ जातस्य तोटय्यनाभ्रयस्य पुष्यानक्षत्रे कर्काटकराशौ जातस्य श्रीशैल पाटीलनाभ्रयस्य रेवतीनक्षत्रे मीनराशौ जातस्य वेङ्कण्ण रामप्पनाभ्रयस्य मृगशिरानक्षत्रे वृषभराशौ जातस्य जयण्डनाभ्रयस्य उत्तराषाढानक्षत्रे मकरराशौ जातस्य विद्यानाम्याः रोहिणीनक्षत्रे वृषभराशौ जातस्य अन्नपूर्णेश्वरीनाम्याः हस्तानक्षत्रे कन्याराशौ जाता जाः रुद्रश्रीनिवासनाभ्रयस्य श्रवणानक्षत्रे मकरराशौ जातस्य उषा राणीनाम्याः ज्येष्ठानक्षत्रे वृश्चिकराशौ जातस्य नागवेणीनाम्याः अनुराधानक्षत्रे वृश्चिकराशौ जाता जाः राघवेन्द्रनाभ्रयस्य चित्तानक्षत्रे कन्याराशौ जातस्य रविकुमारनाभ्रयस्य चित्तानक्षत्रे कन्याराशौ जातस्य लोकेशनाभ्रयस्य अश्विनीनक्षत्रे मेषराशौ जातस्य केयं रामप्रसादनाभ्रयस्य चित्तानक्षत्रे तुलाराशौ जातस्य शिवकुमारनाभ्रयस्य भरणीनक्षत्रे मेषराशौ जातस्य प्रशान्तज्योतिनाम्याः धनिष्ठानक्षत्रे मकरराशौ जातस्य सन्तोषनाभ्रयस्य पूर्वाभाद्रानक्षत्रे कुम्भराशौ जातस्य तेजेशनाभ्रयस्य विशाखानक्षत्रे तुलाराशौ जातस्य मधुकेयसनाभ्रयस्य मघानक्षत्रे सिंहराशौ जातस्य गंगा गोपालाचार्यनाभ्रयस्य शतभिषानक्षत्रे कुम्भराशौ जातस्य बसवराजनाभ्रयस्य मूलानक्षत्रे धनुराशौ जातस्य सुधाराणीनाम्याः शतभिषानक्षत्रे कुम्भराशौ जातस्य विनय गुड्डदमठनाभ्रयस्य आश्लेषानक्षत्रे कर्काटकराशौ जातस्य मुक्ता ज्योतिर्लिङ्गपाटीलनाभ्रयस्य पूर्वाषाढानक्षत्रे मकरराशौ जातस्य गणेशनाभ्रयस्य पूर्वाषाढानक्षत्रे मकरराशौ जातस्य श्रीनिवासनाभ्रयस्य रोहिणीनक्षत्रे वृषभराशौ जातस्य कृष्णमूर्तिभट्टनाभ्रयस्य पूर्वाषाढानक्षत्रे धनुराशौ जातस्य राघवेन्द्रनारायणनायकनाभ्रयस्य विशाखानक्षत्रे तुलाराशौ जातस्य तेजस्विनीनाम्याः विशाखानक्षत्रे तुलाराशौ जाता जाः ज्योतीनाम्याः श्रवणानक्षत्रे मकरराशौ जातस्य गोपालकृष्णभट्टनाभ्रयस्य
शतविशानकृते कुम्भराशोजाताजाः कृपानाम्न्याः आर्द्रानकृते मिथुनराशोजातस्य लक्ष्मीनाम्न्याः मघानकृते सिंहराशोजाताजाः अजय नामधेयस्य अश्विनीनकृते मेषराशोजातस्य केशवमूर्तिनामधेयस्य पुनसोनकृते मिथुनराशोजातस्य राजेश खार्वीनाम्न्याः नामधेयस्य अश्विनीनकृते मेषराशोजातस्य कार्तिक रविनामधेयस्य कृतिकानकृते वृषभराशोजातस्य वीरेश बसवराज नामधेयस्य शतविशानकृते कुम्भराशोजातस्य महेश नामधेयस्य चित्तानकृते तुलाराशोजातस्य हनुमन्तराज नामधेयस्य पुष्यानकृते कर्काटकराशोजातस्य तेजस्विनी नाम्न्याः विशाखानकृते तुलाराशोजातस्य सुनील कुमार नामधेयस्य पूर्वाषाभाद्रानकृते मीनराशोजातस्य विनायक नामधेयस्य मूलानकृते धनुराशोजातस्य बसवराज यम कब्बार नामधेयस्य कब्बूर नामधेयस्य मघानकृते सिंहराशोजातस्य मेघराज नामधेयस्य उत्तरा फल्गुनी नक्षत्रे कन्या राशोजाताजाः बिन्दु नाम्न्याः मूलानकृते धनुराशोजाताजाः चिन्मयी राम आचार्य नामधेयस्य अश्विनी नक्षत्रे मेषराशोजातस्य अच्युतरय्य नामधेयस्य विशाखानकृते तुलाराशोजातस्य धनुष नामधेयस्य पूर्वाषाढानकृते धनुराशोजातस्य जयश्री गौडनामधेयस्य उत्तराषाढानकृते मकरराशोजातस्य विरूपाक्षी नाम्न्याः रोहिणी नक्षत्रे वृषभराशोजातस्य रेवप्प नामधेयस्य स्वाति नक्षत्रे तुलाराशोजातस्य वीणा श्रीनिवासमूर्तिनामधेयस्य भरणी नक्षत्रे मेषराशोजातस्य एटी गोपाल नामधेयस्य पुनसो नक्षत्रे मिथुनराशोजातस्य कार्तिक नामधेयस्य आर्द्रानकृते मिथुनराशोजातस्य मोनिषा नाम्न्याः पुष्यानकृते कर्काटकराशोजातस्य मंजुलादेवी नाम्न्याः मघानकृते सिंहराशोजाताजाः लक्ष्मण ईरय्यनायक नामधेयस्य अश्विनीनक्षत्रे मेषराशोजातस्य गंगाधरनायक नामधेयस्य विशाखानकृते तुलाराशोजातस्य बीजी लीलावती नाम्न्याः भरणीनक्षत्रे मेषराशोजातस्य प्रकाश नामधेयस्य भरणीनक्षत्रे मेषराशोजातस्य उदय कुमार नामधेयस्य पुष्यानक्षत्रे कर्काटकराशोजातस्य लता यन्नामधेयस्य अश्विनीनक्षत्रे मेषराशोजातस्य पीएच लोहित नामधेयस्य भरणीनक्षत्रे मेषराशोजातस्य अरविंद नामधेयस्य अष्टेषानक्षत्रे जातस्य ऋषिकानाम्न्याः चित्तानकृते तुलाराशोजाताजाः विनय नामधेयस्य विशाखानकृते तुलाराशोजाताजाः मंजुनाथ नामधेयस्य मंजुनाथ कोन्ननवर नामधेयस्य शतविशानकृते कुम्भराशोजातस्य संतोष नायक नामधेयस्य शतविशानकृते कुम्भराशोजातस्य उमानाम्न्याः श्रवणानकृते मकरराशोजातस्य वेंकटरमण नामधेयस्य वृषणानकृते वृषभराशोजातस्य भवन भावना नाम्न्याः पूर्वाषाढानकृते मकरराशोजातस्य नागरत्ना नाम्न्याः अनुराधानकृते वृश्चिकराशोजातस्य शारदा नाम्न्याः श्रीनक्षत्रे मेषराशोजातस्य मंजुनाथनामधेयस्य मघानकृते सिंहराशोजातस्य रवि शंकर नामधेयस्य भरणीनक्षत्रे मेषराशोजातस्य जयशंकर नामधेयस्य अनुराधानकृते वृश्चिकराशोजातस्य बसवनगौड कल्लनगौड नामधेयस्य श्रवणानक्षत्रे दानप्पगौडर नामधेयस्य श्रवणानकृते मकरराशोजातस्य जगदीश नामधेयस्य अश्विनीनक्षत्रे मेषराशोजातस्य ओंकार देवेन्द्र पट्टर नामधेयस्य शतविशानकृते कुम्भराशोजातस्य शशिकला नाम्न्याः श्रवणानकृते मकरराशोजातस्य संतोष नामधेयस्य पुष्यानक्षत्रे कर्काटकराशोजातस्य मल्लप्प कौरी नाम्न्याः भरणीनक्षत्रे मेषराशोजातस्य चंद्रशेखर नामधेयस्य रेवतीनक्षत्रे मीनराशोजातस्य यमुनप्प नामधेयस्य चित्तानक्षत्रे तुलाराशोजातस्य सनत कुमार नामधेयस्य चित्तानक्षत्रे कन्याराशोजातस्य लता वेंकटेश नामधेयस्य भरणीनक्षत्रे मेषराशोजातस्य बालकृष्ण शेट्टी नामधेयस्य स्वातिनक्षत्रे तुलाराशोजातस्य एम गोपाल राव नामधेयस्य श्वेता सुप्रीत राव नामधेयस्य सुमंत राव अमृता नाम्न्याः शतविशानकृते कुम्भराशोजातस्य ममता नाम्न्याः मघानकृते सिंहराशोजातस्य राघवेन्द्र शशिकांत नामधेयस्य पुनसोनक्षत्रे मिथुनराशोजातस्य विनायक सी अंगड़ी नामधेयस्य पुष्यानक्षत्रे कर्काटकराशोजातस्य शोभा नाम्न्याः रेवतीनक्षत्रे मीनराशोजाताजाः शिल्पा नाम्न्याः अनुराधानक्षत्रे वृश्चिकराशोजातस्य
हेमंत कुमार नामधेयस्य पुष्यानक्षत्रे कर्काटकराशिजातस्य बिंदु श्रीराम्याः रोहिणी नक्षत्रे वृषभराशिजाताः सतीश शशि कुमार नामधेयस्य अनुराधा नक्षत्रे वृश्चिकराशिजातस्य प्रज्वल विजय नामधेयस्य हस्तानक्षत्रे कन्या राशिजातस्य मणिवाल नामधेयस्य हस्तानक्षत्रे कन्या राशिजातस्य गणेश प्रसाद नारायण शेट्टी नामधेयस्य चित्तानक्षत्रे तुला राशिजातस्य प्रवीण गडेकर नामधेयस्य अश्लेषानक्षत्रे कर्काटकराशिजातस्य रमेश यस्यं नामधेयस्य उत्तराभाद्रा नक्षत्रे मीनराशिजातस्य शैलश्रीराम्याः धनिष्ठानक्षत्रे मकरराशिजातस्य सोमशेखर नामधेयस्य पूर्वाभाद्रा नक्षत्रे कुम्भराशिजातस्य हरीश नामधेयस्य पुष्यानक्षत्रे कर्काटकराशिजातस्य किरण कुमार नामधेयस्य अश्विनी नक्षत्रे मेषराशिजातस्य शरणुदासप्प नामधेयस्य धनिष्ठानक्षत्रे मकरराशिजातस्य मुनिराज नामधेयस्य मघानक्षत्रे सिंहराशिजातस्य राजशेखर नामधेयस्य कृत्तिकानक्षत्रे वृषभराशिजातस्य अजय नामधेयस्य भरणी नक्षत्रे मेषराशिजातस्य रघु नामधेयस्य पुराभाद्रा नक्षत्रे कुम्भराशिजातस्य प्रियदर्शिनी नाम्याः भरणी नक्षत्रे मेषराशिजातायाः प्रवीण नामधेयस्य पुराभाद्रा नक्षत्रे कुम्भराशिजातस्य मधुरानाम्याः मघानक्षत्रे कुम्भराशिजातायाः देवराज नामधेयस्य देवनक्षत्रे गिरीश नामधेयस्य मधुराधानक्षत्रे श्रीकाशिजातस्य शिवराज नामधेयस्य पुरानक्षत्रे कुम्भराशिजातस्य सद्यपनवरनामधेयस्य पुष्कारां नाम्याः नामधेयस्य चित्तानक्षत्रे बसवराजनामधेयस्य श्रीरामकृष्णनामधेयस्य वेदावल्यां मल्लिकार्जुननामधेयस्य विघातानक्षत्रे बालाधरस्य शिवानन्दनामधेयस्य वेदानक्षत्रे नर्मप्पगौडनामधेयस्य अनुराधानक्षत्रे हनुमन्तरेड्डिनामधेयस्य कर्काटकराशिजातस्य हर्षाम्याः कर्काटकराशिजातस्य बसवराज रक्षिहल्लिनामधेयस्य स्वातिनक्षत्रे राशिजातस्य गुरुनञ्जप्पनामधेयस्य भरणी नक्षत्रे मेषराशिजातस्य गुरुसिद्धप्पनामधेयस्य भरणी नक्षत्रे मेषराशिजातस्य किरणा मूर्ति नाम्याः नामधेयस्य रोहिणी नक्षत्रे वृषभराशिजातस्य यशस्विनी नाम्याः ज्येष्ठा नक्षत्रे वृश्चिकराशिजातायाः शिवानंद पाटिल नामधेयस्य मूला नक्षत्रे धनुराशिजातस्य राजकुमार नामधेयस्य चित्ता नक्षत्रे तुला राशिजातस्य पवन कुमार नामधेयस्य पूर्वाभाद्रा नक्षत्रे मीनराशिजातस्य निसर्गप्रिया नाम्याः अनुराधा नक्षत्रे वृश्चिकराशिजातस्य भावनी नामधेयस्य वसंता भावनी नाम्याः रोहिणी नक्षत्रे वृषभराशिजातस्य दीपिका कुमार नामधेयस्य उत्तराषाढा नक्षत्रे मकरराशिजातस्य बसवनगौंड नामधेयस्य अश्विनी नक्षत्रे मेषराशिजातस्य श्रीनिवासगौंड नामधेयस्य अश्विनी नक्षत्रे मेषराशिजातस्य श्वेता रमेश काश्यप नामधेयस्य ज्येष्ठा नक्षत्रे वृश्चिकराशिजातस्य मीनाक्षी नाम्याः अश्विनी नक्षत्रे मेषराशिजातस्य मंजुनाथ नामधेयस्य अश्विनी नक्षत्रे मेषराशिजातस्य भारती नाम्याः आश्लेषा नक्षत्रे कर्काटकराशिजातस्य रमेश नामधेयस्य रमेश नवनी नाम्याः कृत्तिका नक्षत्रे वृषभराशिजातस्य सर्वेषां सहकुटुम्बस्य क्षेमस्थैर्यवीर्यभिषाजुरारोग्य ऐश्वर्याभिवृद्ध्यर्थं धर्मार्थकाममोक्षाख्य चतुर्विधफलपुरुषार्थसिद्ध्यर्थं समस्तविधसौभाग्यप्राप्त्यर्थं सर्वेषाम् आस्तिकभक्तमहाजनानां सपुत्रः पुत्रिकयोः सभ्रातृकयोः साश्रितबन्धुजनवर्गयोश्च जन्माभ्यासात् जन्म प्रभृति एतत्क्षणपर्यन्तं बाल्ये वयसि कौमारे यौवने वार्धकेषु च जाग्रत्स्वप्नसुप्त्यवस्थासु मनोवाक्कायकर्मेन्द्रियज्ञानेन्द्रियव्यापारैः कामक्रोधलोभमोहपदमात्सर्यादिभिः
संभावितानाम् अस्मिन् जन्मनि पूर्वजन्मनि जन्मजन्मान्तरेषु च ब्रह्महत्यासुरापानस्वर्णस्तेज गुरुतल्पगमन उद्भूतानां समरूपपातकानां निक्षिप्ताजाः शरणागताजाः प्रव्राजिताजाः संसर्गनिमित्तानाम् असत्प्रतिग्रहवृक्षच्छेदधान्यरौप्यपुरस्तेजशूद्रप्रेष्यत्व अंत्यहीन सख्य सुतत्यागदार विक्रद मातृद्रोह पितृद्रोह गुरुद्रोह स्वामिद्रोह कृतघ्नत्व निष्ठुर भाषण क्षेत्रहरणादि आतताजित्वदोष परिहारार्थम दत्तापहरण प्रेष्यत्व विघातन परवंचन परनिंदन परधन परदारापहरण मांसादि निषिद्धभक्षण निमित्तानां गार्हस्थ्य पंचमहायज्ञादि अकरण निमित्तानां महापातकानां अतिपातकानां उपपातकानां समपातकानां संकलीकरणानां मलिनीकरणानां अपात्रीकरणानां जातिभ्रंशकरणानां प्रकीर्णकानां जागृतः सकृत्कृतानां अज्ञानतश्च अभ्यस्तानां निरन्तराभ्यस्तानां चिरकालाभ्यस्तानाम् एवं नवानां नवविधानां बहूनां बहुविधानां सर्वेषां पापानाम् अपनोदनार्थं महादेवादीनां प्रसारार्थम् आदित्यात्मक श्रीरुद्रप्रसारार्थं शरीरे वर्तमान वर्तिष्यमाण समस्तरोगपीठपरिहारद्वारा क्षिप्र आरोग्यसिद्ध्यर्थम् इष्टदेवता कुलदेवता प्रसारार्थं प्रसादेन करिष्यमाण कर्मणः अतिशयफलसिद्ध्यर्थं परेः कृत क्रियमाण करिष्यमाण सकल मंत्रतंत्र यंत्र औषध विषचूर्ण प्रयोग कृत्याजनित सकल उपद्रवशान्त्यर्थम् आध्यात्मिक आदिदैविक आदिभौतिक नवतमजनित तापत्रय निवृत्त्यर्थं गृहे वसतां द्विपदां चतुष्पदां च नीरोग्यशतायुष्यसिद्ध्यर्थं पुत्रपौत्र धनधान्य तेजो लक्ष्म्यादि सकल समृद्ध्यर्थम् श्री बसवेश्वर क्षेत्रे सान्निध्याभिवृद्धिपूर्वक नित्योत्सव पक्षोत्सव मासोत्सव संवत्सरोत्सवादीनां दिने दिने अभिवृद्ध्यर्थं क्षेत्रे संकल्पित जीर्णोद्धार कार्यः निर्विघ्नेन परिसमाप्त्यर्थं श्री बसवेश्वरस्य पूर्ण अनुग्रह प्रसारसिद्ध्यर्थं श्री परमेश्वर प्रीत्यर्थम् अतिरुद्र महाजागम महाप्रायश्चित्त मंगल शिवाराधनं कर्म करिष्ये आचार्य द्वारा कारयिष्ये ओम निर्विघ्नेन परिसमाप्त्यर्थं गणपति प्रार्थनं करिष्ये ओम भद्रं कर्णे विष्णुजामदेवाः भद्रं पश्येमाक्षभिर्जत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः यशेव देवहितं यदायुः स्वस्ति निन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ओम शांति शांति शांतिः ओम नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेऽस्तु लंबोदराजीकरन्ताय विघ्ननाशने शिवसुताय श्रीवरदमूर्तये नमः महागणपतये नमः प्रार्थनां समर्पयामि ओम नमो षण्माघवे सेनान्ये दिशाञ्चपतये नमो नमः दक्षेभ्यो हरिकेशेभ्यः पशूनां मृते नमो नमः सुस्पिञ्जराज पृथीपते पृथीनां मृते नमो नमः बभ्रुषाय व्याधिनेन्द्राणां मृते नमो नमः हरिकेशाजोपवीतिने पुष्टानां मृते नमो नमः भवस्य हेत्ति जगतां मृते नमो नमः रुद्राय तदाविने क्षेत्राणां मृते नमो नमः श्रूताजाहन्त्याजमनानां मृते नमो नमः रोहिता हृदये क्षाणां मृते नमो नमः मन्त्रिणे पाणिजारक्षाणां मृते नमो नमः भुवन्ते वारिवस्त्राजौषधीनां मृते नमो नमः उच्चैर्घोषाजाक्रन्दतिर्तीनां मृते नमो नमः कृष्णवीताजिधामतिस्तनां मृते नमः नमः सहमानाय व्याधिन आव्याधिनीनां मृते नमो नमः कुभाय निषङ्गिणे स्तेनानां मृते नमो नमः निषङ्गिण ईशुधिमते तस्कराणां मृते नमो नमः पंचते परिपंचते स्ताजूनां मृते नमो नमः निचेरवे प्रजनाजारण्यानां मृते नमो नमः श्रीकाभिभ्यो जिगागुंसभ्यो मुष्टां मृते नमो नमः सिमद्भ्यो नक्तञ्जरद्भ्यो प्रगन्धानां मृते नमो नमः उष्णीषिणे गिरिचराज कुलञ्चानां मृते नमो नमः ईशुमद्भ्यो तन्वाभिभ्यश्च वो नमो नमः आतन्वारेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आजत्सद्भ्यो विसृजद्भ्यश्च वो नमो नमः स्यद्भ्यो विद्यद्भ्यश्च वो नमो नमः आसीनेभ्यश्च दानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमः तिष्ठद्भ्यो दावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमः अश्वेभ्यो अश्वपतिभ्यश्च वो नमः नमः व्याधिनीभ्यो विद्यन्तीभ्यश्च वो नमो नमः उगणाभ्यश्च गंहरेभ्यश्च वो नमो नमः वृक्षेभ्यो वृक्षपतिभ्यश्च वो नमो नमः व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमः गणेभ्यो गणपतिभ्यश्च वो नमो नमः विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमः महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमः रथिभ्यो रथेभ्यश्च वो नमो नमः रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यश्च वो नमो नमः क्षत्रभ्यः संग्रहेतभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः इषकृभ्यो नगृभ्यश्च वो नमो नमः मृगजभ्यश्च वो नमो नमः श्वभ्यश्वपतिभ्यश्च वो नमः
नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कवर्दिने च व्युक्तकेताय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिविविष्टाय च नमो मीरुष्टमाय च शुभते च नमो ह्रस्वाय च वामनाय च नमो बृहते च परशीजसे च नमो वृद्धाय च संवर्धने च नमो अग्रिजाय च प्रथमाय च नमः आशवे चाचिराय च नमः शीघ्रिजाय च शीभ्याय च नमः ऊर्जाय च वस्तुन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परदाय च नमो मध्यमाय च पगल्भाय च नमो जघन्याय च बुद्धिजाय च नमः सोऽभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः पूर्वर्याय च खल्याय च नमः श्लोक्याय च रावसान्याय च नमो वल्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुरेणाय च आशुरथाय च नमः शूराय च वभिन्ते च नमो वर्मिणे च वरोथिने च नमो ब्रह्मिणे च कवचने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो दृष्टवे च प्रभृशाय च नमो दूताय च प्रहिताय च नमो शङ्गणे च श्रुतिमते च नमस्तीक्ष्णे शवेतायुधने च नमः स्वायुधाय च सुदन्दने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः सूद्याय च सरस्याय च नमो लाद्याय च वैशन्ताय च नमः कूप्याय च वट्याय च नमो वर्षाय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः एध्रजाय च रूप्याय च नमो वाच्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुवाय च नमः सोमाय च रुद्राय च नमः साम्राय च अरुणाय च नमः शृङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय च नमः शम्भवे च वजोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च कूल्याय च नमः पार्याय च पार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आतार्याय च आद्याय च नमः शुष्प्याय च भेन्याय च नमः सिकत्याय च प्रवाह्याय च नमः ईरण्याय च प्रपथ्याय च नमः किंशिराय च दक्षिणाय च नमः कवर्दिने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमः कल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेष्ठ्याय च नमः पाकुं सव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय च रप्याय च नमः ऊर्व्याय च सूर्याय च नमः पर्ण्याय च पर्णशुद्ध्याय च नमो गुणमाणाय च विघ्नते च नमः आखिरते च प्रखिरते च नमो वक्किरिकेभ्यो देवानागं हृदयेभ्यो नमो क्षीणकेभ्यो नमो चिन्केभ्यो नमः आनिर्हतेभ्यो नमः आमीवक्केभ्यः ओम शांति शांति शांति। ओम सहस्राणि सहस्रधा बाहुवोस्तव हेतजाता सामीशानो भगवः पराचीना मुखाकृति सहस्राणि सहस्रशोजे रुद्रादिभूम्यां तेषाकं सहस्रजोदने वसन्वार्मसि साम्ब सदाशिवरुद्रानं भूर्भुवस्वरोम् आवाहयामि आवाहित साम्ब सदाशिवरुद्राज नमः ध्यानं समर्पयामि आवाहनं समर्पयामि पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि स्नानं करिष्ये। ओं नमो भगवते रुद्राय हरिः ओं नमस्ते रुद्रमञ्जव उतोतशवे नमः नमस्ते अस्तुरन्मने बाहुभ्यामृते नमः यात ईशु शिवतमा शिवं बभूवते नमः शिवाशरव्या जातवतजानो रुद्रमृजा याते रुद्रशिवातनोरघोरापापकाशिनी तजानस्तनवासन्तमजा गिरिशन्ताभिषाकृषिः यामिषुं गिरिशन्तहस्तेव वर्षस्तवे शिवाङ्गिरित्रदां कुरुमाहिकुं स्वेः पुरुषं जगत् शिवेन वचसा त्वा गिरिशाच्छावदांसि यथा नस्रवमिद्यगरयक्ष्मकं समरासत अध्यपोतदसि वक्ता प्रथमो दैव्योऽभिषक् अहेगस्तसर्वान् भजन् सर्वा अष्टजातधान्यः असौ यस्ताम्रो अरुण उदबभ्रसमङ्गलः ये ते मागुं रुद्राभितो दिक्षुषिदाः सहस्रशो वैशाखं भेदयीमहे असौ यो सर्पतनीलग्रीवो विलोकितः उतीनं गोपादशन्नदर्शन्नदहार्यः उतीनं विश्वाभूतार्धरष्टो वृडजातिरः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीडुरे अथो ये अस्तिरत्वारोहन्तेभ्यो कर्णमः प्रमुञ्च छन्दनस्तवभजोदार्तिजोर्यां याश्चते हस्त इषवः पराता भगवो पप अवतत्यथपुस्तकं सहस्राक्षरेषुभे विशीर्यशल्यानां मुखा शिवो न स्मना भव विद्यन्तनुः च वर्धिनो शल्यो बाणवागुं उता अनेशन्दस्येषव आभुरस्य निसङ्गति याते हेतुर्मेढुष्टमहस्ते बभूवते तनुः तजास्मान् विश्वतस्तमजक्ष्मदा परिभुजा नमस्ते अस्वाजुषाजाना तदा विष्णवे उभाभ्यां नमो बाहुभ्यान्तवधन्दने परिते धन्दनो हेतुरस्मान् मृणक्तो विश्वतः अथो ज ईशुधिस्तवारे अस्मन्निषेहितं शम्भवे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय सर्वेश्वराय सदाशिवाय शङ्कराय मृत्युञ्जयाय श्रीमन्महादेवाय नमः। नमो हिरण्यमाहवे सेनान्ये दिशान्तवर्ते
ओम मोहृण्डवाहवेशे नान्ये दिशान्तप्रचैर्मोर्मोक्षेभ्यो हरिकेशेभ्यक्षूदामृतैर्मोर्मस्तुञ्जराज ऋषीपते पथिनामृतैर्मोर्मोव्रजानिव्यातामृतैर्मोर्मो हरिकेशायोपवीतने पुष्टामृतैर्मोर्मोपवस्य हेत्ति जगतामृतैर्मोर्मो रुद्राया तदाविने क्षेत्रामृतैर्मोर्मसूतायाहन्त्याजवनामृतैर्मोर्मो रोहिताय स्थपतये वृक्षामृतैर्मोर्मो नृणे वाणिजानकक्षामृतैर्मोर्मो भुवन्तजयवानिवस्त्राजौषधैरामृतैर्मोर्म उच्चैर्घोषाजा कृन्दजैर्तेजामृतैर्मोर्मक्षवीताजधावते सत्वरां पतये नमः नमः सहपानाय व्याधिनाव्याधिनीनामृतैर्मोर्मः कुकुभाय विषङ्गिणे स्तेनामृतैर्मोर्मो विषङ्गिण ईशो धीमते तस्करामृतैर्मोर्मो विन्दुरेस्ताजूनामृतैर्मोर्मो निषेरवे परिचरायारण्यामृतैर्मोर्मस्तकाभ्यो दिशागुम्भ्यो वष्टामृतैर्मोर्मो शिवद्भ्यो नक्तुञ्जरद्भक्तगन्तामृतैर्मोर्म उष्णीषिणे गिरिचराय कुलुञ्चामृतैर्मोर्म इषुवद्भ्यो तन्वाभिभ्यस्तवोर्मोर्म आतन्वानेभ्यः प्रतिदधानेभ्यस्तवोर्मोर्म आयच्छद्भ्यो विसृजद्भ्यस्तवोर्मोर्मोऽस्यद्भ्यो विद्युद्भ्यस्तवोर्मोर्म आसीनेभ्यश्चरानेभ्यस्तवोर्मोर्म सुपद्भ्यो जाग्रद्भ्यस्तवोर्मोर्मस्तिष्ठद्भ्यो तावद्भ्यस्त वो नमो नमस्ताभ्यस्वावरिभ्यस्तवो नमो नमो अश्वेभ्योऽष्टपदिभ्यस्तवो नमः नमो भवाय च रुद्रा नम आव्याधिनेभ्यो विद्युन्देभ्यस्तवो नमो नमो उगणाभ्यस्त्रगुंहतेभ्यस्तवो नमो नमो क्षेभ्यो क्षवरिभ्यस्तवो नमो नमो व्रातेभ्यो व्रातपतिभ्यस्तवो नमो नमो गणेभ्यो गणपतिभ्यस्तवो नमो नमो विरूपेभ्यो विश्वरूपेभ्यस्तवो नमो नमो महद्भ्याक्षुल्लकेभ्यस्त वो नमो नमो रथिभ्यो रथेभ्यस्तवो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यस्तेनादिभ्यस्तवो नमो नमः क्षत्रभ्यः संग्रहेतृभ्यश्च वो नमो नमः सक्षभ्यो रथकारेभ्यस्तवो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः इषकृभ्यो तन्मकृभ्यश्च वो नमो नमो मृगजभ्यस्वनिभ्यश्च वो नमो नमः श्वभ्यश्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युत्तकेताय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च श्रीविष्टाय च नमो मीषुष्टमाय च शुभदये च नमो अक्षस्वाय च वामनाय च नमो बृहते च वृषीयते च नमो वृद्धाय च संवृध्वने च नमो ग्रियाय च प्रथमाय च नमः आशवेचादिराय च नमः शीघ्रजाय च शेभ्याय च नमः ऊर्व्याय च वस्तुन्याय च नमः स्रोतस्याय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च पूर्वजाय च प्रदाय च नमो मध्यमाय च वगर्भाय च नमो जघन्याय च बुद्धिजाय च नमः सोऽभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च खल्याय च नमः श्लोक्याय च वसान्याय च नमो विद्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुरेणाय च आसुरथाय च नमः शूराय च विन्दते च नमो वर्मिणे च वरोधिने च नमो बिम्बिने च कवचने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो दृष्णवे च प्रवर्षाय च नमो दूताय च प्रहिताय च नमो निहिङ्गणे च श्रुतिमते च नमस्तीक्ष्णे सवे च युने च नमः स्वायुधाय च सुदन्दने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः सूद्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय च नावट्याय च नमो वृष्याय च वृष्ट्याय च नमो मेघ्याय च विद्युत्याय च नमः एध्याय च दार्त्याय च नमो वात्याय च रेष्मियाय च नमो वास्तव्याय च वास्तुवाय च नमः सोमाय च रुद्राय च नमः साम्राय च अरुणाय च नमः शृङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रेवधाय च दूरेवधाय च नमो हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमः साराय च नमः शम्भवे च मजोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः तीर्थ्याय च कूल्याय च नमः पार्याय च पार्याय च नमः प्रतरणाय च उत्तरणाय च नमः आतार्याय च लाद्याय च नमः शस्याय च भेन्याय च नमः सिकत्याय च प्रवाह्याय च नमः हिरण्याय च प्रपथ्याय च नमः किगुंसिलाय च दक्षिणाय च नमः कवर्धने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमः कल्प्याय च गेष्ट्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेष्ठ्याय च नमः स्वागुंसव्याय च रदस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय च लोलप्याय च नमः ऊर्व्याय च सौर्म्याय च नमः पर्ण्याय च पर्णशद्याय च नमो बगुरमाणाय च विघ्नते च नमः आखिलते च प्रखिलते नमो वक्किरिकेभ्यो देवानागुंहृदयेभ्यो नमो क्षीणकेभ्यो नमो विचिन्नकेभ्यो नमः आनिर्हतेभ्यो नमः आमीवत्केभ्यः
द्रापे अन्धसस्पदे दरिद्रन्दीलोहिता येषां पुरुषाणाम् येषां पशूनां लाभैर्मारोपो येषां किञ्चिदावद यातेर्दृशिवादरो शिवा विश्वाः भेषति शिवारुद्रस्य भेषति तजाडोषति इमागुं रुद्राय तपसे वर्धने क्षरद्वीराज प्रभरामहे पतिं यथा नश्यवसद्विपदे चतुष्पदे विश्वं पुष्टङ्ग्रामे अस्मिन्ननातुरं मृडानो रुद्रोतरो मे स्कृतक्षरद्वीराय तपसा विधेमते यच्छन्दजोष्टपटुराजिते पितातश्यामतवर्धप्रणीतौ मानो भान्तपुतमानोद्भगं मानोक्षन्दपुतमानोक्षितं मानोपधे पितरं मोदभादनं प्रजामानः सर्वोर्द्ररीरिषः मानस्तोकेतन जयमान आयुषिमा लोकोषु मानो अश्वेषुरीरिषः वीरान् मानोर्द्रभावितो वधेर्हविष्पन्दो नमसा विधेमते आरात्ते गोघ्न उत पूरुषघ्ने क्षितद्वीराज सुन्दरस्मेते अस्तु रक्षा च नो अधिजदेव प्रोह्यथा च रश्चर्म यच्छद्विरः आह स्तु हि श्रुतं गर्तुसंयुवानं मृगन्नभीवं वहस्तुमुग्रं मृडाचरित्रेर्द्रस्तमानो अन्यन्ते अस्मनिवन्दु सेना आह परिणो रुद्रस्य हेतर्पणक्तपरित्वेषस्मरघाजोः अवस्थिरामघवद्भस्तनुष्वमेद्वस्तोकाय तनजाय वृडया नीढुष्टमशिवतम शिवो न स्वरा भव परमे वृक्षायुनं विशालकृतिमतार आचरपिनाकं बिभ्रदागहि विकिरीदविलोहितमस्ते अस्तु भगवः यास्ते सहस्रगुंहेतजोऽन्यवस्मन्निवपन्तुताः सहस्राणि सहस्रधा बाहुवोस्तवहेतजः सा सामीशारो भगवः पराचीनामुखाकृति सहस्राणि सहस्रशोजे रुद्रारि भूम्यां तेषाकुं सहस्रयोजनैव धन्वारिर्मसि अस्मिन् महत्यर्णवे अन्तरिक्षे भवाधि नीलग्रीवा श्रीगण्ठा शर्वाधः क्षमातराः नीलग्रीवा श्रीगण्ठादिवं रुद्रा उपस्थिताः ये वृक्षेषु नीलग्रीवा विलोहिताः ये भूतादावधिपरजोभिषेकासक्तवर्जिनः ये अन्नेषु विद्यन्ति पात्रेषुरोचनान् ये पथाम्बतिरक्षितैलवराजविदः ये तीर्थानि प्रचरन्तिगावन्तोषिङ्गिनः य एतावन्तश्च भोजागुं सप्तदिशो रुद्राविदस्थिरे तेषागुं सहस्रजोजनैव धन्वारिमसि नमो रुद्रेभ्यो जय पृथिव्याञ्जे अन्तरिक्षे जय दिव्येषां नम्बातो वर्षमिषवस्तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रदेशेर्दशोदीर्दशोर्द्रास्तेभ्यो नमस्ते नो प्रजन्तेजं विष्णोजस्तरोद्वेष्टितं भोजम्भेर्धामि हर नमः पार्वतीवरदे हर हर महादेव त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् एते सहस्रमजितं पाशामृत्यो प्रत्याजन्तवे तान् यज्ञस्य माजनासर्वानवेदामहे मृत्यवे स्वाहा ओं नमो भगवते रुद्राज विष्णवे मृत्युन्मे पाहि सदाशिवो महाभिषेक स्नानं समर्पयामि वस्त्रं समर्पयामि उपवीतं समर्पयामि आभरणं समर्पयामि गन्धान् समर्पयामि अक्षतान् समर्पयामि पुष्पाणि च समर्पयामि नम पूजां करिष्ये ओं महादेवाय नमः ओं वामायै नमः ज्येष्ठायै नमः रौद्रै नमः कालिनी नमः कलविकलनीर्मः बलविकलनीर्मः बलप्रवथिन्नीर्मः मनोन्मन्नीर्मः नवशक्तिपूजां समर्पयामि ओं नमो भगवते सर्वभूतात्मने सकलगुणशक्तियुक्ताय योगाय योगपद्मपीठात्मने नमः सुवर्णपीठं कल्पयामि स्वात्मसमस्तपदं शुद्धं त्वामद्य परमेश्वर अरण्याभिवहव्यासं मूर्त्याम् आवाहयाम्यहम् ओं भूर्भुवस्वरों सशक्तिसाङ्गसायुधसमाहारपरिवार सर्वालङ्कारभूषितश्री साम्बसदाजुमूर्तरेर्वं भूर्भुवस्वरों आवाहयामि आवाहितो भव संस्थापितो भव सन्निहितो भव निरुद्धो भव अवगुण्डितो भव अमृतीकरणो भव व्याप्तो भव सुप्रसन्नवरदो भव क्षमस्वासान्निध्यं गुरु ओं तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् अमर्गमिदमर्घ्यं वामरे वृषि पङ्क्तिष्ठन्दः सदाशिवरुद्रो देवता बिभ्रद्दोर्भिः कुठारं मृगमभजवरो सुप्रसन्नो महेशः नानालङ्कारदीप्तं सरसिन्द्रजो व्याघ्रजन्मात्तवासाः जेजो मुक्तापरागामृतरसकलिताप्तिप्रपञ्चवक्त्रः त्र्यक्षः कोटिरकोटिघटिततुहिनरोच्चिष्कलोत्तुङ्गमौलिः लं पृथिव्यात्मने नमः गन्धं नृप्यामि आकाशात्मने नमः पुष्पं नृप्यामि वायुवात्मने नमः धूपं नृप्यामि ठम् अमृतात्मने नमः नैवेद्यं नृप्यामि संसोमात्मने नमः ताम्बूलं समर्पयामि गन्धानि पञ्चोपचारीनं पूज्य सकलाराधनैः स्वस्तिमस्तु ओं महादेवाय नमः महेश्वराय नमः शङ्कराय नमः वृषभध्वजाय नमः कृत्तिवासने नमः कामाङ्गनाशनाय नमः देवदेवेशाय नमः श्रीकण्ठाय नमः हराय नमः पार्वतीव्रजय नमः रुद्राय नमः शिवाय नमः द्वादशनाम पूजां समर्पयामि वनस्पतिरसोत्पन्नो गन्धाढ्यो धूपोत्तमः आघ्रेयः सर्वदेवानां धूपोऽयं प्रतिगृह्यताम् ॐ वनस्पतिरसोत्पन्नो गन्धाढ्यो धूपोत्तमः आघ्रेयः सर्वदेवानां धूपोऽयं प्रतिगृह्यतां धूपमाघ्रापयामि साध्यं त्रिवर्तसंयुक्तं मन्दिरा योजितं मया दीपं ग्रहाणदेवेश त्रैलोक्यमिरापः दीपं दर्शयामि नैवेद्यार्थे
विश्वामित्र ऋषिः गायत्री छन्दस्विदा देवता तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् इत्थम् अमृती भव सत्यं वर्तेन परिषिञ्चामि शाम्ब सदाशिवरुद्राज नमः महागणाधीश्वराय नमः नैवेद्यार्थिरं नालिकेरकं च कदलीफलं महानैवेद्यं निवेदयामि तत्सदमृतमस्तु अमृतोपश्रमसी स्वाहा ओम प्राणाय स्वाहा अपानाय स्वाहा ज्ञानाय स्वाहा उदानाय स्वाहा ध्यानाय स्वाहा ओम ब्रह्मणे स्वाहा कृपया परिरक्ष्यतां मध्ये मध्ये समर्पयामि साम्ब सदाशिवरुद्राज नमः महागणाधीश्वराय नमः समर्पितनालिकेरकं च कदलीफलं महानैवेद्यं विसर्जयामि तृप्तिरस्तु अधिक पुण्यफल प्राप्त्यर्थे वेदोक्त मंगल नीराजने विनियोगः ओम सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्वमां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः श्यामाय नमो बलविकरणाय नमो बलाय नमो बलप्रवधाय सर्वभूतगमनाय नमो नमोन्मनाय नमः अघोरेभ्यो घोरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानां सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो ईशानः सर्वविद्यानां सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानस्रोम् चान्द्रण्यश्चादृते बान्धनरागं सङ्गृह्णानीति द्वादशारत्नेरसनाभवति द्वादशमासा संवत्सरा संवत्सरमेवावरुन्धे औञ्जीभवति ऊर्ध्विञ्जाः ऊर्ध्वमेवावरुन्धे चित्रानक्षत्रं भवति चित्रं वा एतत्रं वा यरश्वमेरस्वमध्यै वेदोक्तकर्पूरमङ्गलनीराजनदीपं दर्शयामि रक्षान्धारयामि ओम गणानां त्वा गणपतिं भवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनः शृण्वन्नोतिभिः श्रीरसादनं श्रीविघ्नेश्वराय नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय सर्वेश्वराय सदाशिवाय शङ्कराय मृत्युञ्जयाय श्रीमन्महादेवाय नमः यो वेदादौ स्वरः प्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रगतिलेनस्य यः परस्य महेश्वरः साम्ब सदाशिवरुद्राय नमः महागणाधीश्वराय नमः वेदोक्तमन्त्रपुष्पाञ्जलिं समर्पयामि यानि कानि च पापानि धर्मान्तर्गतानि च तानि तानि विनश्यन्ति प्रदक्षिणपदे पदे पापोऽहं पापात्मा पापसम्भवः ग्राहि मां कृपया देवशरणागतवत्सल प्रदक्षिणनमस्कारादि सर्वोपचारपूजाः समर्पयामि पश्चात् प्रसन्नपूजां करिष्ये ओम महादेवाय नमः महेश्वराय नमः शंकराय नमः वृषभध्वजाय नमः कृत्तिवासरे नमः कामांगनाशनाय नमः देवदेवेशाय नमः श्रीकण्ठाय नमः हराय नमः पार्वतीपतये नमः रुद्राय नमः शिवाय नमः प्रसन्नपूजां समर्पयामि प्रसन्नार्घ्यं समर्पयामि महा ओम सुमुखाय नमः एकदन्ताय नमः कपिलाय नमः गजकर्णकाय नमः लम्बोदराय नमः विकटाय नमः विघ्नाय नमः गणाधिपाय नमः धूम्रकेतवे नमः गणाध्यक्षाय नमः भालचन्द्राय नमः गजाननाय नमः महागणपतये नमः प्रसन्नपूजां प्रसन्नार्घ्यं समर्पयामि यस्य स्मृत्याजना मोक्त्या पूजा यज्ञक्रियादिषु न्यूनं सम्पूर्णदान्याति सद्यो वन्देतमच्युतम् इतः पूर्वं प्राणबुद्धिदेहधर्माधिकारतः जाग्रत्स्वप्नवृत्त्यवस्थासु मनसा वाचा कर्मणास्ताभ्यां पद्भ्याम् उदरेण शिष्टाय श्रुतं यत्कृतं यद्दत्तं यदुक्तं यदाचरितं तत्सर्वं ब्रह्मार्पणं भवतु कायेन वाचा मनसेन्द्रियैर्वाध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै सदाशिवाय समर्पयामि अनेन मङ्गलशिवाराधनकर्मणा श्रीपरमेश्वरः प्रीयतां तत्सद्ब्रह्मार्पणमस्तु स्वस्ति श्रद्धां मेधां यशः प्रज्ञां विद्यां बुद्धिं श्रियं बलम् आयुष्यं धैर्यमारोग्यं देहि मे परमेश्वरा ओम इडादेवहोर्मनुर्यज्जनेर्बृहस्पतिरुक्था वदानिषगं सृजद्विश्वे देवासु उक्तवाचः पृथिवीमातर्मामाहिकं सेर्मधुमनिष्ये मधुजनिष्ये मधुभक्ष्यामि मधुवदिष्यामि मधुमतीं देवेभ्यो वाचबुद्ध्यासकं शुश्रूषेण्या मनुष्ये विस्तम्मा देवा अवन्तु शोभायै पितरोऽनुवदन्तु ओम शान्तिः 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 हरिः ओम।